EPG पाठशालायाम् अत्र भवतीनां च स्वागतम्। मम नाम विद्यते महानंद झा। अहं श्रीलाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठे नवदेहल्यां न्यायवैशेषिक विभागे कार्यरतोऽस्मि। अद्य न्यायसिद्धान्तमुक्तावल्याः किञ्चित् विवरणम् अहं प्रस्तौमि। तावत् भारतीयं दर्शनं तावत् द्विधा विभक्तं विद्यते, आस्तिकं नास्तिकं च। आस्तिकेषु दर्शनेषु न्याय वैशेषिक सांख्ययोग मीमांसा वेदांत दर्शनानि षड्संख्याकानि सन्ति। एवं च नास्तिकेषु दर्शनेषु जैन, चार्वाक, माध्यमिक, सौत्रांतिक, वैभाषिक एतानि षड्संख्याकानि सन्ति। नास्तिक दर्शनानि च चार्वाक, जैन, माध्यमिक, योगाचार, सौत्रांतिक, वैभाषिकाख्यानि षड् सन्ति। आस्तिकेषु दर्शनेषु एतद् दर्शनम् अन्यतमं महत्त्वं च विद्यते। ग्रन्थेऽस्मिन् न्यायवैशेषिकोभयदर्शनस्य सिद्धान्ताः निरूपिताः सन्ति। न्यायवैशेषिकदर्शनस्य महत्त्वविषये महान्तः अर्थशास्त्रज्ञाः कौटिल्यमहानुभावाः विद्युद्देशप्रकरणे अर्थशास्त्रे नामके ग्रन्थे इत्थं निगदितवान्। प्रदीपः सर्वविद्यानाम् उपायः सर्वकर्मणाम् आश्रयः सर्वधर्माणां सेयमान्वीक्षिकी मता। प्रस्तुत ग्रन्थस्य रचयिता श्री विश्वनाथ पंचानन भट्टाचार्यः अस्ति। यद्यपि ग्रन्थकारेण पूर्वं कारिकावली एव रचिता, किन्तु राजीव नामके शिष्ये दयां कृत्वा मुक्तावली टीकापि तेनैव विरचिता। यथोक्तं स्वयं ग्रन्थकारेण विश्वनाथेन निजनिर्मितकारिकावलीम् अतिसंक्षिप्तचिरन्तनोक्तिभिः विशदीकर्वाणि कौतुकान् ननु राजीव दयावशं वद। भारतीयदर्शनस्य सिद्धान्तानां ज्ञानं प्राप्तुम् एतद्दर्शनस्य न्यायवैशेषिकदर्शनस्य ज्ञानम् अत्यावश्यकं विद्यते। न्यायवैशेषिकदर्शनस्यापि तत्त्वानि ज्ञातुं न्यायसिद्धान्तमुक्तावल्याः ज्ञानम् अत्यावश्यकं भवति। अस्य ग्रन्थस्य महत्त्वविषये अन्यत् किं ब्रूमः, किन्तु अयं ग्रन्थः अत्यन्तः उपादेयः आदरणीयस्य विद्यते। तत्रादौ पृथ्वीनिरूपणं। विश्वनाथ पंचानन भट्टाचार्य विरचित मुक्तावल्यां पृथिव्यप्तेजो वायवाकाशकाल दिगात्मनांसि नवद्रव्याणि परिगणितानि सन्ति। तेषु द्रव्येष्वन्यतमं पृथ्वीनामकं द्रव्यं विद्यते। पृथिव्याः लक्षणं गन्धवत्वं विद्यते। गन्धः पृथिव्यां समवायसम्बन्धेन तिष्ठति। गन्धः गुणः, पृथिवी च द्रव्यम्, अतः उभयोः सम्बन्धः समवाय एव। गन्धस्य कारणं पृथिवी भवति। यदि समवायसम्बन्धस्य प्रवेशो न स्यात् तदा सर्वस्यैव जन्यभूतस्य कार्यस्य कारणं कालः भवति। एतावता गन्धस्यापि कारणं काल एव स्यात्। अतः तत्र लक्षणे भवति अतिव्याप्तिदोषः। अतः समवायसम्बन्धस्य प्रवेशः विद्यते। समवायसम्बन्धेन गन्धस्य कारणं कालः न भवति, अपितु पृथिवी एव। कालस्तु कालिकसम्बन्धेन गन्धस्य कारणं भवति। पृथिव्यां 14 गुणाः समवायसम्बन्धेन तिष्ठन्ति। ते च गुणाः स्पर्शः, संख्या, परिमाणं, पृथक्त्वं, संयोगः, विभागः, परत्वं, अपरत्वं, वेगः, गुरुत्वं, द्रवत्वं, रूपं, रसः, गन्धश्च। इयं पृथिवी द्विविधा, नित्या अनित्या च। परमाणुरूपा पृथिवी नित्या, द्वेणुकादिरूपा च अनित्या। पुनः अनित्या पृथिवी त्रिविधा, शरीरेन्द्रियविषयभेदात् योनिज अयोनिज भेदेन शरीरं तावत् द्विविधं भवति। तत्रापि योनिजं जरायुज अंडज भेदेन द्विविधं। देवशरीराणां नारकीणां च शरीरम् अयोनिजं। चित्रमाध्यमेन पृथिव्याः दिग्दर्शनं क्रियते। पृथ्वी तावत् द्विधा विद्यते, नित्या अनित्या च।
तत्र नित्या भवति परमाणुरूपा, अनित्या कार्यरूपा द्वेणुकादिरूपा। सैव अनित्या पृथ्वी पुनः त्रिविधा शरीर इंद्रिय विषय भेदेन। तत्र इंद्रियं घ्राणेन्द्रियं विषयः द्वेणुकादि ब्रह्मांड पर्यन्तः शरीरस्य भेदद्वयं विद्यते, योनिजम् अयोनिजं च। तत्रापि योनिजं जरायुजम् अंडजं भेदेन द्विविधं, जरायुजं मनुष्यादि शरीरम्, अंडजं च सर्पादि शरीरम्। अयोनिजमपि शरीरं द्विविधं, स्वेदजम् उद्भिजं च। स्वेदजं कृमिदंशादिः, उद्भिज्जं वृक्षादिः। पृथ्वीत्वजाति सिद्धिश्च मया प्रस्तूयते। विश्वनाथः कारिकायां वदति तत्र क्षितिर्गन्धेतुः नानारूपवती मता। अस्यार्थो विद्यते गन्धसमवायिकारणं। यद्यपि पृथिव्याः लक्षणं तु गन्धवत्वमात्रं भवितुं शक्यते, तथापि गन्धहेतुः इत्यत्र हेतुपदोपन्यासेन गन्धकारणत्वम् आगच्छति। अत्र समाधानं विद्यते। पृथ्वीत्वजातौ प्रमाणप्रदर्शनाय लक्षणवाक्ये हेतुपदस्योपयोगः विद्यते। पृथ्वीत्वजातिसिद्धौ अनुमानप्रमाणं विद्यते। तच्चानुमानमित्थं समवायसम्बन्धावच्छिन्न गन्धत्वावच्छिन्न गन्धनिष्ठकार्यता निरूपिताया तादात्म्यसम्बन्धावच्छिन्ना पृथ्वीनिष्ठा कारणता सा किंचित् धर्मावच्छिन्ना कारणतात्वात् घटनिष्ठकार्यता निरूपित कपालनिष्ठकारणतावत्। यथा कपालनिष्ठा कारणता कपालत्वावच्छिन्ना, तथैव पृथ्वीनिष्ठा कारणतापि पृथ्वीत्वधर्मावच्छिन्ना। अनेन अनुमानबलेन पृथ्वी एव गन्धस्य कारणम् इति वक्तुं शक्यते। तथा च गन्धसमवायिकारणत्वं पृथ्वीत्वं गन्धसमवायिकारणतावच्छेदकतया पृथ्वीत्वजातिः सिद्ध्यति। अन्यूनानतिप्रसक्तधर्म एव अवच्छेदको भवति। पृथ्वीत्वं पृथिव्यामेव तिष्ठति, न न्यूने नातिरिक्ते, अतः पृथ्वीत्वं जातिः। पृथ्वी यदि गन्धस्य कारणं न स्यात् तदा गन्धस्योत्पत्तिः कारणं विनैव स्यात्, किन्तु कारणं विना न कुत्रापि कार्योत्पत्तिर्जायते। अन्यथा जलं विनैव पिपासा शान्तिः स्यात्, भोजनं विनैव बुभुक्षा शान्तिश्च स्यात्, किन्तु नैतादृशं भवति। अतः गन्धस्य कारणं पृथ्वी, कारणता पृथिव्यां, कारणतावच्छेदकं पृथ्वीत्वं सैव जातिः। अधुना पाषाणे गन्धसिद्धिः कथं भवति इति अत्र प्रस्तूयते। गन्धसमवायिकारणत्वं पृथिव्याः लक्षणम्। इदं लक्षणं सर्वत्र पृथिव्यां गच्छति। अत्र एका शंका भवति, पाषाणे कुत्रापि गन्धोत्पलब्धिर्न दृश्यते। पाषाणस्तु पृथिवी, किन्तु पाषाणे गन्धाभावात् तत्र कथं पृथिवीत्वं स्यात्। एवञ्च गन्धवत्वलक्षणस्य पाषाणे असत्वात् अव्याप्तिदोषः स्यात् इति न शङ्कनीयः। पाषाणेऽपि गन्धसत्वात्। पाषाणे गन्धाभावसाधकानुमानमस्ति। पाषाणः न पृथिवी गन्धाभाववत्वात्। अत्र गन्धाभावहेतुना पाषाणे पृथ्वीत्वस्य निराकरणं क्रियते, किन्तु गन्धाभावहेतुः न सद्धेतुः अपितु स्वरूपासिद्धनामकः हेत्वाभासः विद्यते। पाषाणे पृथ्वीत्वम् अस्ति, अतः तत्र गन्धानुमानं भवति। पाषाणः गन्धवान् पृथ्वीत्वात् घटवत्। पाषाणे अनुत्कटगन्धस्य सत्वात् तस्य प्रतीतिः न भवति, उत्कटगन्धस्यैव प्रतीतिर्जायते। यदि पाषाणे गन्धस्य उपलब्धिर्न स्यात् तदा पाषाणभस्मनि गन्धप्रतीतिः कथं स्यात्। भस्मनि गन्धस्य उपलब्धिर्भवति, अतः तस्य उपादानभूते पाषाणेऽपि गन्धः स्वीकरणीयः। यतो हि यद्द्रव्यं यद्द्रव्यध्वंसजन्यं तदुपादानोपादेयम् इति अनुमानेन पाषाणे पृथ्वीत्वसिद्धौ सुतरां तत्र गन्धसिद्धिः। अतः परं पृथिव्याः गुणाः चतुर्विंशतिसङ्ख्याकेषु गुणेषु मध्ये पृथिव्यां 14 गुणाः भवन्ति। ते च स्पर्शः,
संख्या परिमाणं पृथक्त्वं संयोगः विभागः परत्वं अपरत्वं वेगाख्य संस्कारः गुरुत्वं द्रवत्वं रूपं रसः गन्धः एतेषु गुणेषु मध्ये रूप रस गंध स्पर्शाः विशेषगुणाः शेषाः दशसंख्याकाः सामान्यगुणाः पृथिव्यां तिष्ठन्ति। एतावता पृथिव्यां 14 गुणाः सन्ति। एते गुणाः समवायसम्बन्धेन पृथिव्यां तिष्ठन्ति, नान्येन सम्बन्धेन गुणगुणिनोः समवायात्। अधुना पृथिव्याः साधर्म्यं वैधर्म्यं च प्रस्तूयते। समानो धर्मो येषां ते सधर्माणः तस्य भावः साधर्म्यम् एवं विरुद्धो धर्मो येषां ते विधर्माणः तस्य भावः वैधर्म्यम्। पृथिव्याः साधर्म्यं तावत् द्रव्यत्वं गुणवत्वं परत्वत्वं अपरत्वत्वं मूर्तत्वं क्रियावत्वं वेगवत्वं भौतत्वं स्पर्शवत्वं द्रव्य समवायी कारणत्वं रूपवत्वं रसवत्वं प्रत्यक्ष विषयत्वं गुरुत्ववत्वं नैमित्तिक द्रवत्वत्वं विशेष गुणवत्वं च। एवमेव एतद्भिन्न धर्मवत्वं एतस्याः वैधर्म्यं यथा सांसिद्धिक द्रवत्वत्वम् इत्यादि तदुक्तं कारिकावल्यां यदुक्तं यस्य साधर्म्यं वैधर्म्यम् इतरस्य तत्। अधुना पृथिव्याः भेदाः प्रस्तूयते। द्विविधा पृथिवी नित्या अनित्या च। तत्र नित्या परमाणुरूपा द्वणुकादिरूपा अनित्या। अनित्या पृथिवी पुनः त्रिविधा शरीरेन्द्रिय विषयभेदात् शरीरञ्च योनिजा योनिजभेदात् द्विविधं योनिजं शरीरं पुनः द्विविधं जरायुजम् अंडजं च। तत्र जरायुजं मनुष्यादिशरीरम् अंडजं सर्पादिशरीरम् अयोनिजमपि शरीरं द्विविधं स्वेदजम् उद्भिज्जं च। तत्र स्वेदज शरीरं कृमिदंशादीनां वृक्षादीनां शरीरम् उद्भिज्जं भवति। परमाणुपुञ्जवादीनां मतम् अत्र प्रस्तूयते। कथं सिद्ध्यति अवयविसिद्धिश्च अत्र प्रस्तूयते। न्यायशास्त्रे अवयवः भिन्नः अवयवी च भिन्नः उभयोः स्वातन्त्र्येण सत्ता विद्यते। अवयवी अवयवेषु समवायसम्बन्धेन तिष्ठति। बौद्धाः उभयोः स्वतन्त्ररूपेण सत्तां न स्वीकुर्वन्ति। तेषां मते अवयवीभूतस्य पदार्थस्य नास्ति स्वतन्त्रसत्ता परमाणुसमूहस्यैव अवयवीरूपत्वात्। अतः पार्थक्येन अवयवी न स्वीकरणीयः। परमाणुस्तावत् अतीन्द्रियः। तर्हि अतीन्द्रियसमुदायभूतस्य घटस्य कथं प्रत्यक्षत्वम् इति जिज्ञासायां बौद्धाः वदन्ति। एकस्य परमाणोः अप्रत्यक्षेपि परमाणुसमूहस्य प्रत्यक्षे न कोऽपि बाधकः। यथा एकस्य केशस्य प्रत्यक्षत्वं न भवति किन्तु केशसमूहस्य प्रत्यक्षत्वम् उपपद्यते, तथैव अत्रापि परमाणुसमूहस्य घटस्य प्रत्यक्षत्वं भवत्येव। अत्र नैयायिकः पुनः बौद्धं पृच्छति। एको स्थूलः इति प्रतीतिः सर्वेषां भवति, सा च प्रतीतिः प्रामाणिकी भवति। अस्याः प्रतीतेः अपलापः नैव सम्भवति। बौद्धमते अस्य कथं समाधानं स्यात्? बौद्धः तत्र समाधानं प्रस्तौति। यथा सर्षपादिधान्यानां राशिभाव प्राप्तानां बहूनाम् एको महान् धान्यराशिः इति प्रत्यक्षात्मिका प्रतीतिः भवति। तत्र धान्यराशिसमुदायगत एकत्वं महत्त्वं चादाय सा प्रतीतिः भवति। तथैव परमाणुसमूहगतम् एकत्वम् आदाय एको महान् घटः इति प्रत्यक्षप्रतीतिः भविष्यति। एतावता अवयवातिरिक्तः नास्ति कश्चित् अवयवी। नैयायिकः एतन्मतं खण्डयति। परमाणोरतीन्द्रियत्वेन तत्समूहस्यापि प्रत्यक्षत्वं नैव सम्भवति। न्यायमते परमाणुः परमसूक्ष्मः निरवयवः अतीन्द्रियः नित्यश्च। बौद्धमते उत्पत्तिविनाशवन्तः
क्षणिकाः प्रतिक्षणं संघातभावापन्नाश्च परमाणवः भवन्ति। तथा च परमाणोरतीन्द्रियत्वेन महत्परिमाणशून्यत्वेन अप्रत्यक्षतया तत्समूहस्यापि प्रत्यक्षविषयत्वासंभवात्। तथा च सत्संख्याकाः अंधसमूहो न पश्यति इति न्यायेन स्वभावतः अतीन्द्रियाः परमाणवः संहताः अपि न प्रत्यक्षविषयाः भवितुमर्हन्ति। दूरस्थकेशस्तु न अतीन्द्रियः समीपे सति एकस्यापि केशस्य प्रत्यक्षत्वं भवत्येव। दूरत्वमेव केशप्रत्यक्षे बाधकं। केशस्य न स्वाभाविकम् अतीन्द्रियत्वं केशसमुदायस्यापि स्वाभाविकप्रत्यक्षत्वं। वस्तुतः यदतीन्द्रियं तत्समुदायः प्रत्यक्षः इति न स्वीकुर्मः, किन्तु प्रतिक्षणभिन्नेषु परमाणुषु ये कपाल घटादिव्यपदेशभाजः परमाणुसमुदायः ते नातीन्द्रियाः, अतः ते चक्षुषा गृह्यन्ते। ये तु पूर्वतनाः सन्ति ते अतीन्द्रियाः, अतो न दृश्यन्ते इति मन्वानः बौद्धाः कथयन्ति। अदृश्यपरमाणुपुञ्जस्य उत्पत्तिर्जायते, एवं च दृश्यपरमाणुपुञ्जस्य प्रत्यक्षत्वे च दृश्यवस्तुनः उपादानं नैव भवति। अतः कार्योत्पत्तिकाले अदृश्यपरमाणुपुञ्जात् दृश्यपरमाणुपुञ्जात्मकस्य घटस्य उत्पत्तिः बौद्धमते कथमपि नैव संभवति। यदि अदृश्यस्य दृश्योपादानत्वं स्वीक्रियते चेत् चक्षुरुष्मादिसन्ततेरपि कदाचित् दृश्यत्वप्रसङ्गः स्यात्। पूर्वपक्षिणां बौद्धानां पुनरत्र जिज्ञासा भवति यत् अतितप्ततैलादौ कथम अदृश्यदहनावयवैः दृश्यदहनोत्पत्तिः भवति। समाधानं च नैयायिकः करोति यत् तत्र तैलान्तः पातिभिः दृश्यदहनावयवैरेव स्थूलदहनोत्पत्तिः भवति, न तु अदृश्यदहनावयवैः भवति। एतावता अवयवी भिन्नः अवयवश्च भिन्नः अवयवी च उत्पत्तिविनाशशाली भवति, अतः तस्य अनित्यत्वम्। अधुना परमाणुः कथं सिद्ध्यति इति अत्र प्रस्तूयते। न्यायशास्त्रे च रूपादि 24 संख्याकाः गुणाः अतीव प्रसिद्धाः सन्ति। तेषु गुणेषु मध्ये एकः परिमाणनामको गुणः विद्यते। तस्य परिमाणस्य अणु, महत्, दीर्घं, ह्रस्वम् इति 4 भेदाः सन्ति। अणुपरिमाणस्यैव भेदविशेषोऽयं परमाणुः। शास्त्रकाराः परमाणोः स्वरूपम् इत्थं प्रतिपादयन्ति। जालान्तर्गते भानौ यत् सूक्ष्मं दृश्यते रजः तस्य 6ठतमो भागः परमाणुरित्यभिधीयते। गवाक्षगत सूर्यकिरणे भासमानं यत् सूक्ष्मतमं रजः चक्षुषा गृह्यते तत् त्रेणुकम्। त्रस्रेणुः सावयवः चाक्षुषद्रव्यत्वात् पटवत्, एवं च त्रस्रेणोरवयवाः सावयवाः महदारम्भकत्वात् कपालवत्। यत्र महदारम्भकत्वं तत्र सावयवत्वम् इति व्याप्तिः। महदारम्भकत्वं नाम महत्परिमाणविशिष्टद्रव्यजनकत्वं। महत्परिमाणविशिष्टस्य त्रेणुकस्य जनकत्वात् द्विणुकस्यापि सावयवत्वं सिद्ध्यति। परमाणुद्वयसंयोगात् द्विणुकोत्पत्तिः भवति। अत्र एका जिज्ञासा जायते, यथा त्रिणुकावयवाः सावयवाः भवन्ति तथैव द्विणुकावयवाः परमाणवोऽपि सावयवाः स्युः। अनुमानप्रकारश्चेत्थं परमाणवः सावयवाः द्रव्यारम्भकत्वात् कपालवत्। सावयवत्वेन च परमाणूनाम् उत्पन्नत्वम् अनित्यत्वं च भवतु इति नैव वक्तुं शक्यते। यतोहि यदि परमाणुः सावयवः स्यात् तदा अनवस्थादोषप्रसङ्गः। तथा हि घटस्य अवयवाः घटानाम् अवयवाः तेषामपि पुनः अवयवाः इति अवयवप्रवाहस्य अनन्तत्वे अनवस्थायाः प्रसङ्गः स्यात्। अतः सावयवद्रव्यजनकं सावयवमेव भवेत् इति वक्तुं नैव युज्यते। पुनः कश्चिदत्र ब्रूयात् अनवस्था स्यात् तदा का हानिः इत्यपि न।
तथा सति मेरुसरसपयोः परिमाणसाम्यप्रसङ्गः स्यात्। उभयत्र अवयवानाम् आनन्त्येन अवयवसङ्ख्यायाः समानत्वात् न केनापि मेरुसरसपयोः साम्यं स्वीक्रियते। तथा च अन्यथानुपपत्त्या मूलावयवसङ्ख्यातारतम्येनैव मेरुसरसपयोः परिमाणतारतम्यम् इति स्वीकरणीयम्। एतावता परिमाणतारतम्यसिद्ध्यर्थं निरवयवाः अन्त्यावयवाः स्वीकरणीयाः। एवं च अवयवप्रवाहस्य कुत्रचित् विश्रामः स्वीकर्तव्यः। महत्परिमाणतारतम्यस्य यथा गगनादौ विश्रामः स एव अविभाज्यः निरवयवः नित्यः परमाणुः सिद्ध्यति। अधुना पार्थिवशरीरं किम् इति अत्र प्रस्तूयते। पृथिव्याः त्रयो भेदाः भवन्ति, शरीरम्, इन्द्रियं, विषयभेदात्। तत्र शरीरस्य लक्षणं भवति चेष्टावत् अन्त्यावयवत्वे सति गन्धवत्वम्। अत्र यदि चेष्टावत् पदं नोपादीयते चेत् अन्त्यावयवित्वे सति गन्धवत्वमात्रलक्षणे कृते मृतशरीरेऽपि लक्षणं गच्छति तन्नोचितम्। अतः चेष्टावत्पदस्य उपादानं भवति। अन्त्यावयवित्वपदानुपादाने चेष्टावत् गन्धवत्वमात्रलक्षणे हस्तादावपि एतल्लक्षणं गच्छति, तत्र अतिव्याप्तिः भवति। अतः अन्त्यावयवित्वपदम् उपात्तम्। अन्त्यावयवित्वे सति चेष्टावत्वम् इत्येव लक्षणविधाने जलादौ लक्षणं गच्छति। अतः तत्र अतिव्याप्तिवारणाय गन्धवत्वमपि लक्षणे अवश्यं योजनीयं। गन्धवत्वपदस्य लक्षणे प्रवेशात् जलादौ नातिव्याप्तिः, जलादौ गन्धाभावात्। इदं पार्थिवशरीरं योनिजादिभेदेन द्विविधं भवति। उक्तञ्च विश्वनाथपञ्चाननभट्टाचार्येण कारिकावल्यां योनिजादिभवेद्देहम् इन्द्रियं घ्राणलक्षणं। तत्र योनिजम् अयोनिजञ्च शरीरं द्विविधं भवति। योनिजं नाम शुक्रशोणितसम्मेलनजन्यं स्त्रीगर्भवासात् योनिद्वारा जातं योनिजम्। एवमेव जरायुजं नाम गर्भवेष्टनचर्मपुटकं जरायुः तज्जन्यं जरायुजम्। अण्डजञ्च गर्भवेष्टनहस्तजन्यसुक्तिकटाः तज्जन्यम् अण्डजम्। तत्र जरायुजं मानुषपशुमृगादीनां भवति। अण्डजञ्च शरीरं सर्पविहङ्गमादीनां बोध्यम्। अयोनिजशरीरमपि अनेकविधं भवति। शरीरनिःसृतजलबिन्दुः तज्जन्यं स्वेदजम्। एवं च पृथिव्यादिक्षेत्रमूर्ध्वं भित्त्वा यज्जायते तद् उद्भिज्जं। वृक्षादिकं शरीरम् अयोनिजं भवति। देवनारकीयादिशरीरमपि अयोनिजमेव भवति। तेषां धर्मविशेषेभ्यः अणुभ्यः उत्पन्नत्वात्। योनिं विना न शरीरम् इति अत्र योनिपदं कारणमात्रपरं मनुष्यशरीरपरं वा बोध्यं। मनुष्यादिशरीरस्य पार्थिवत्वं साधयन् ग्रन्थकारः वदति। मनुष्यशरीरं पार्थिवं समवायेन गन्धवत्वात्। शरीरे तावत् क्लेदोष्मादेरपि उपलम्भात् जलीयत्वादिकमपि कथं न स्यात् इति जिज्ञासायां समाधानं भवति यत् तत्र जलत्वपृथ्वीत्वादिना साङ्कर्यदोषः स्यात्। यतो हि पृथ्वीत्वाभाववति सरिज्जले जलत्वं, जलत्वाभाववति च घटे पृथ्वीत्वं। द्वयोः जलत्वपृथ्वीत्वयोः समावेशः मनुष्यशरीरे भवति। अतः परस्परात्यन्ताभावसमानाधिकरणधर्मयोरेकत्र समावेशः संकरः इति साङ्कर्यस्योपस्थितिः भवति। एतद्दोषनिवारणार्थं यदि पृथ्वीत्वं विहाय जलीयत्वमेव भवतु इत्यपि वक्तुं नैव शक्यते। क्लेदादीनां विनाशे सति मनुष्यशरीरे शरीरत्वेन इदं शरीरम् इति प्रत्यभिज्ञानं जायते। तेन मनुष्यशरीरं पार्थिवं गन्धवत्वात् इति पार्थिवत्वसिद्धौ मनुष्यादिशरीरस्य
पृथिवीत्वं निराबाधं तत्र पांचभौतिकत्वव्यवहारस्तु पंचभूतजन्यत्वं बोध्यं शरीरत्वञ्च अत्र न जातिः पृथिवीत्वादिना सांकर्यात् पृथिवीत्वं विहाय शरीरत्वं जलादिषु विद्यते शरीरत्वं विहाय पृथिवीत्वं घटादौ विद्यते मनुष्य शरीरे तु शरीरत्वं पृथिवीत्वं उभयं विद्यते अतः सांकर्य दोषात् शरीरत्वं न जाति किंतु चेष्टाश्रयत्वं शरीरत्वं चेष्टा च हिताहित प्राप्ति परिहारार्थानुकूला क्रिया सा च क्रिया समवायेन शरीरे तिष्ठति अतः समवायेन चेष्टावत्वं शरीरस्य लक्षणं सुनिष्पन्नं भवति। अधुना वृक्षादीनां शरीरत्वम् अस्ति न वा इति जिज्ञासायां किंचित् अत्र प्रस्तूयते। वृक्षादीनां शरीरत्वं चेष्टाश्रयत्वं शरीरस्य लक्षणम् एतल्लक्षणं वृक्षे न गच्छति अतः तत्र शरीरलक्षणस्य भवति अव्याप्तिः। एतद्दोष निराकरणाय नैयायिकः वदति यत् वृक्षेपि हितस्य जलस्य या प्राप्तिः अहितस्य वह्निज्वालादेश्च यः परिहारः तदात्मिका या क्रिया तदाश्रयत्वात् शरीरत्वसमन्वयात् तत्र न कोऽपि दोषः नाव्याप्ति दोषः। एवं च वृक्षे आध्यात्मिक वायोः प्राणाख्यवायोर्वा संबंधात् तत्र शरीरत्वव्यवहारो जायते। यदि कश्चिद् एवं पृच्छति यद् वृक्षे आध्यात्मिक वायु संबंधे किं मानम् इति चेत् वृक्षभग्ने क्षते वा पुनः तत्र संरोहणादिकं दृश्यते एतावता तत्र वायुसंबंधः अनुमीयते तच्चानुमानं भवति वृक्षादिः प्राणवान् भग्नावच्छेदेन क्षतावच्छेदेन च संरोहणवत्वात् अस्मदादिशरीरवत्। अतएव वृक्षादेः कर्मफल संबंध प्रतिपादनात् भाष्यकार व्यासवचनयोः मध्ये व्यासवचनं बलवत् इति सिद्ध्यति। व्यासवचनं तावत् इत्थं नर्मदातीरसंजाताः सरलार्जुनपादपाः नर्मदातोय संस्पर्शात् ते यान्ति परमां गतिम्। भाष्यकारवचनञ्च इत्थं गुरुं हुंकृत्य तुंकृत्य विप्रं निर्जित्यवादतः श्मशाने जायते वृक्षः कंकगृद्धोपसेवितः। एतावता वृक्षयोनिं प्राप्नोति जीवः इति भावः। चेष्टाश्रयत्वं यत् शरीरलक्षणं कृतं तल्लक्षणं तु हस्तपादादावपि गच्छति अतः अन्त्यावयवित्वेन लक्षणं कार्यम् अर्थात् अन्त्यावयवित्वे सति चेष्टाश्रयत्वं शरीरस्य लक्षणम्। अधुना पृथिव्याः ये त्रयो भेदाः सन्ति तेषां भेदानां मध्ये विषयसंज्ञकोऽपि एकः भेदः। तत्र पार्थिव इन्द्रियं किं प्रत्यक्षकरणत्वे सति गन्धवत्वं पार्थिवेन्द्रियस्य लक्षणं तच्चेन्द्रियं घ्राणम् अनुमानप्रकारश्च इत्थं घ्राणेन्द्रियं पार्थिवं रूपादिषु मध्ये गन्धस्यैव व्यञ्जकत्वात् यथा कुंकुम गन्धाभिव्यञ्जकं गोघृतं पार्थिवं भवति तथा घ्राणेन्द्रियमपि गन्धस्यैव ग्राहकं पार्थिवं भवति। घ्राणेन्द्रियसन्निकर्षोऽपि गन्धमात्रस्यैव व्यञ्जको भवति अतः तत्र अतिव्याप्तिदोषवारणाय द्रव्यत्वे सति इति विशेषणं देयं। घ्राणेन्द्रियसन्निकर्षे द्रव्यत्वम् अस्ति अतः तत्र न अतिव्याप्तिदोषः। पार्थिवविषयः उपभोगसाधनत्वे सति गन्धवत्वं पार्थिवविषयस्य लक्षणं सुखदुःखात्यन्तसाक्षात्कारः उपभोगः तत्प्रयोजकः सर्वोपि विषयः सर्वमपि कार्यं धर्माधर्मात्मकम् अदृष्टजन्यं भवति। कार्यरूपपृथिव्याः अपि शरीरेन्द्रियविषयभेदेन विभागो विद्यते अतः परमाणौ विषयत्वम् अस्ति इति नैव मन्तव्यम्। विषयो द्वेणुकादिश्च ब्रह्माण्डान्त उदाहृतः इति कारिकया कार्यरूपपृथिव्या एव
त्रिप्रकारेण विभजनात् शरीरेन्द्रिययोरपि विषयत्वात् तत्र पृथक् विभागः कथम् इति जिज्ञासायां यद्यपि शरीरेन्द्रिययोः अपि विषयत्वेन संग्रहः विद्यते तथापि शिष्यबुद्धिवैषद्यार्थम् अस्याः पृथिव्याः त्रयो भेदाः वर्णिताः सन्ति। अधुना विषयसंग्रहः मया प्रस्तूयते। न्यायशास्त्रे तत्रापि न्यायसिद्धान्तमुक्तावल्यां नवद्रव्याणि प्रथितानि सन्ति। क्षित्यप्तेजो मरुद्व्योम कालदिग्देहिनो मनः द्रव्याणि इत्यनया कारिकया नवद्रव्याणां तत्र प्रस्तुतिकरणं ग्रन्थकारैः विहितं विद्यते। तत्रापि पृथिव्याः यद् विवरणं ग्रन्थकृता प्रोक्तं तत् सुतरां श्लाघ्यं विद्यते। अत्र न्यायशास्त्रे प्रसिद्धेषु नवसु द्रव्येषु पृथ्वीनामकं द्रव्यं प्रथमतया भजते। अस्यामेव पृथिव्यां सर्वाधिकाश्चत्वारः विशेषगुणाः सन्ति। ते च विशेषगुणाः रूपरसगन्धस्पर्शसंज्ञकाः। अन्यत्र कुत्रापि एतादृशसंख्याकाः गुणाः विशेषरूपेण न तिष्ठन्ति इत्यस्ति पृथिव्याः वैशिष्ट्यं। पृथ्वीनिरूपणकाले ग्रन्थकारेण आध्यात्मिक वृक्षादीनां शरीरत्वं तत्रापि आध्यात्मिक वायोः सम्बन्धः तस्य त्रयो भेदाः शरीर इंद्रिय विषय भेदेन शरीरस्यापि भेदद्वयम् इंद्रियस्य घ्राणात्मकम् एकम् इंद्रियं विषयस्य च सरित् समुद्रादि भेदेन अनेक भेदाः तत्र वर्णिताः सन्ति। एवमेव अस्मिन् प्रकरणे 15 विषयाः निरूपिताः सन्ति। सामान्यतया ग्रन्थपरिचय मुखेन पूर्वभागे अस्माभिः यत् प्रोक्तं तत् भवद्भिः अवधेयम् इत्युक्त्वा अहम् अत्रैव विरमामि। धन्यवादः।